वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा येनाक्षरसमानायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां स्वागतम्। अद्य वयं सति सप्तमी विषये किञ्चित् अभ्यासं कुर्मः। ततः पूर्वम् एकवारं माहेश्वराणि सूत्राणि पठित्वा अग्रे चलामः। लक्ष्मी महोदय भवती एकवारं माहेश्वराणि सूत्राणि पठतु। माहेश्वर सूत्राणि आ इ ऋ लृ ए औं ए ऐ औंच हयवरट् लन् न्यमगणनं जबै गडदश जबगडदश ख फ छ ट थ छ ट तौ कपै शशसर् हल् इति माहेश्वर सूत्राणि। ऐ उन् आ इ उन् नास्ति, ऐ उन्। उत्तमं, धन्यवादाः। सति सप्तमी अथवा सत् सप्तमी इत्युक्ते किं? कोऽपि वक्तुम् इच्छन्ति वा? का वक्तुम् इच्छति? आङ्ग्लभाषायां वक्तुं शक्नोमि। वदतु वदतु। आं वदतु। Two actions happening in an unspecified time. There is no mention of a specific time, like Rama comes at 7 o'clock. It shows Rama eats when his father comes. सत्यं. सो क्रियाद्वयं प्रचलति. एका क्रिया अन्यां क्रियां सूचयति, ज्ञापयति. So one kriya indicates the other kriya. This is a special usage which is very very unique to Sanskritam. So we cannot do an exact translation in other languages. Sati Saptami is something which is very unique or specific to Sanskritam. So atra Ramah agachati. Ramah kada agachati ityukte मध्याह्नम् आगच्छति अथवा सप्तवादने आगच्छति इति वयम् उत्तरं दातुं शक्नुमः। तद् एकं विषयम्। अपरं विषयम् इत्युक्ते रामः कदा आगच्छति? यदा पिता आगतवान् तदा रामः आगच्छति. When the father came, the same time Rama also came. So this is another way. So this yada tada, when we can try this yada tada in one more way, which is called as Sati Saptami. So mostly all the sentences which have this yada tada correlative can be rephrased using the Sati Saptami option. So yada pita agatavan tada putraha pratyagachati. When did the putra came? When the father came, the son also came. So there are two ways of indicating the time. One is he came at the specific time, or this happened when another thing was happening. So the one which अत्र क्रियाद्वयं प्रचलति. एका क्रिया अन्यां क्रियां सूचयति, ज्ञापयति. सो अत्र पश्यन्तु, यदा पिता आगतवान् तदा पुत्रः प्रत्यागच्छति. सो पितरि आगतवती सति, when father came, putrah also pratyagachati. Putrah also came iti arthah atra. So this yada tada, we are removing this yada and tada, and we are rephrasing the sentence using the Saptami Vibhakti. So that is why this is called as Saptami. Since Saptami Vibhakti is used, we call it as Saptami. Since Sati, it also mentions, this Sati is implied. Like
वयं वि टेक् अद्याहृतं खलु तादृशं यत्र कुत्र सतिसप्तमी अस्ति तत्र सति इति तत्र इम्प्लैड् अर्थः अद्याहृत अर्थः अस्ति एव अतः एव सतिसप्तमी अथवा सत्सप्तमी इति अत्र नाम अस्ति सो अत्र देर् आर् टु क्रिया आगमनक्रिया प्रत्यागमनक्रिया इति क्रियाद्वयं प्रचलति द्वयोः कर्तृपदमपि भिन्नः एव अत्र पिता आगतवान् अत्र पुत्रः प्रत्यागतवान् सो दिस् इस् नाट् सम्थिङ्ग् लैक् त प्रत्यय त्वा प्रत्यय रामः गत्वा रामः पठित्वा वनं गतवान् अत्र रामः एव पठितवान् रामः एव वनं गतवान् तादृशम् अत्र नास्ति अत्र आगमनक्रियायाः कर्ता पिता अस्ति प्रत्यागमनक्रियायाः कर्ता पुत्रः सो दिस् हेपन्ड् वेन् दिस् आल्सो हेपन्ड् इति अर्थः सो अत्र आगमनक्रिया ज्ञापयति किं करोति आगमनक्रिया अन्यक्रियायाः समयं प्रति सूचयति ज्ञापयति अतः एव ज्ञापकक्रिया इति अस्य नाम पुत्रः प्रत्यागतवान् कदा आगतवान् पिता कदा प्रत्यागतवान् इत्युक्ते यदा पिता आगतवान् तदा पुत्रः अपि प्रत्यागतवान् इति अर्थः सो दिस् आगमनम् इस् इण्डिकेटिङ्ग् आर् इन्फार्मिङ्ग् आर् सूचयति किं सूचयति पुत्रस्य प्रत्यागमनं सूचयति सो दिस् इस् काल्ड् अस् ज्ञापकक्रिया the another kriya which is not known or which is not specific which is indicated through the jnapaka kriya is the jnapya kriya to be known that which is to be known jnapaka kriya is the one which informs us the happening of another kriya whereas this jnapya kriya is the one which we desire to know so there are two kriyas one is a jnapaka kriya the other is jnapya kriya so atra कुत्र सप्तमी प्रयोगं कर्तव्यम् इत्युक्ते यत्र ज्ञापकक्रिया अस्ति ज्ञापकक्रियायाः सप्तमी प्रयोगः क्रियते तदर्थमेव सतिसप्तमी इति अस्य नाम अस्ति सो वी आल् नो दट् आगतवान् इति यद्यपि तद् क्रियां सूचयति एषः एतत् पदं सुबन्तमेव आगतवान् इति सुबन्तमेव so it can have saptami vibhakti आगतवान् इति क्रियाम् आगमनक्रियां सूचयति किन्तु एतत् सुबन्धपदम् अस्ति अतः सप्तमी प्रयोगः अत्र कर्तुं शक्यते तदा अन्यत् किम् अस्ति आगतवान् इति कस्य विशेषणं पितुः विशेषणं कः आगतवान् पिता आगतवान् का आगतवती माता आगतवती के आगतवन्तः पितरः आगतवन्तः इति अत्र विशेषणविशेष्यभावः अस्ति अत्र ज्ञापकक्रियायाः तस्य आश्रयशब्दस्य दिस् पिता इस् अ आश्रयशब्द आफ् आगतवान् दिस् आगतवान् इस् अ विशेषणं टु पिता सो दिस् पिता इस् काल्ड् अस् आश्रयशब्दः सो द्वयोः अपि विशेषणविशेष्यभावः अस्ति इति कारणात् सप्तमी प्रयोगः क्रियते सो ज्ञापकक्रियायाः सप्तमी क्रियते ज्ञापकक्रियायाः आश्रयशब्दः पिता अस्ति अतः तस्यापि सप्तमी प्रयोगः क्रियते सो किं भवति पितरि पिता इत्यस्य सप्तमी पितरि आगतवान् तस्य सप्तमी किम् आगतवती पितरि आगतवती पुत्रः प्रत्यागच्छति तत्र यदा तदा निष्कास्य यत् पदम् अन्यक्रियां सूचयति तत् पदं सप्तमी प्रयोगं करणीयं तस्य आश्रयशब्दस्यापि विशेषणविशेष्यभावम् अनुसृत्य सप्तमी प्रयोगं क्रियते सो पितरि आगतवती सति पुत्रः प्रत्यागच्छति so this is a specific unique thing which is very common to Sanskritam किमपि अत्र क्लेशः अस्ति वा अवगमने so we have come across this Saptami Prayog Mahodaya the padam bhavati uktavati ashraya kriya ashraya shabdah okay astu te dhanyavadah itukte ashraya shabdah itukte the dependent padam on this the padam which is dependent on this kriya so it can be either
karta or karma depending upon the pratyaya. So we know ta pratyaya, it can be a visheshanam to kartrupadam as well as karma padam. So atra, so instead of specifically telling kartrupadam, we say it as ekamisham. So instead of telling kartrupadam or karma padam, we say it as ashraya shabda to avoid doubts. It can be either kartrupadam or karma padam depending upon the pratyaya. If it is a tavatu pratyaya, it will be specifically to kartrupadam. If it is a karma ta pratyaya, it can be a visheshanam to karma padam as well as kartrupadam depending upon the dhatu. If it is a sakarmaka or gamana gatyartaka, if it is a gatyartaka, then can be visheshanam to karma kartrupadam also. Gataha, Ramaha gataha. We saw that earlier, right? Ramaha ramena vanam gatam tadapi sadhu eva. Ramaha vanam gataha tadapi sadhu eva. So atra gataha iti karma padasya api visheshanam bhavitum arhati, kartrupadasya api visheshanam bhavitum arhati. So depending upon the visheshana vishesha bhava, we have to convert the other one also to saptami. So we have to identify the visheshana vishesha bhava. किमपि अन्ये Mahodaya, can you give one example? एकम् अत्र पश्यन्तु यदा पिता फॉर गत्यर्थक Mahodaya. अत्रापि यदा पिता आगतः तत्रापि प्रयोगं कर्तुं शक्नुमः. यदा पिता गतः तदा पुत्रः पठति. सो किं भवति अत्र पिता गतः इति अस्ति खलु. अत्र पिता गतः इति अस्ति. गतः इति गत्यर्थकधातुः. So it can be a visheshanam to karma padam as well as kartrupadam. अत्र कर्तृपदस्य विशेषणरूपेण अस्ति पिता गतः इति अस्ति. सो अत्र आश्रयशब्दः कः पिता. सो पितरि किं भवति गते गतः इत्यस्य सप्तमी किं गते पुत्रः पठति. पितरि गते पुत्रः पठति. यदा पिता कार्यालयं गतः तदा पुत्रः पठति इति अस्ति चेत् अत्र क्लेशः भवति खलु. कस्य विशेषणं गतः इति कस्य विशेषणं कार्यालयस्य वा पिता शब्दस्य वा इत्युक्ते निश्चयेन गतः इति पिता शब्दस्य एव. सो पितरि गते पुत्रः पठति. पितरि कार्यालयं गते पुत्रः पठति. अवगतं वा. रामेण वनं गतम्. So this gatyarthaka pada means that gataha gachati, that pada is called gatyarthaka pada va. यत्र यत्र गमनक्रिया चलनम् अथवा गमनं मोशन् इत्यादि अस्ति तत्र गत्यर्थकधातु इति अस्ति. पतति गच्छति आगच्छति चलति इत्यादि यत्र क्रिया मध्ये अपि चलनस्य रूपमस्ति तत्र गत्यर्थकधातुः इति उच्यते. सो तत्र कर्मपदस्य कर्तृपदस्य द्वयोः अपि रूपेण वयं विशेषणरूपेण स्वीकर्तुं शक्नुमः. अस्मिन् विषये वयं पूर्वमेव अस्माभिः पठितं. तत्र सो हसति इत्यादि उदाहरणं गत्यर्थकधातुः अथवा अकर्मकधातुः अथवा सकर्मकधातुः इति धातुः त्रिषु रूपेषु त्रिषु विभागेषु विभक्ताः सन्ति. अत्र सकर्मकधातुः अस्ति चेत् केवलं कर्मपदस्य एव रूपं भवति विशेषणं.
किन्तु अकर्मकः अस्ति चेत् इट् केन् बि विशेषणं टु कर्तृपदम् आल्सो. गत्यर्थकः अस्ति चेत् इट् केन् बि विशेषणं टु बोत् कर्तृपदम् as well as कर्मपदं. द्वयोः अपि रूपं भवति. अत्र पश्यन्तु, रामः पाठं पठितवान्, रामः पठितवान्, रामौ पठितवान्, पठितवन्तौ, रामाः पठितवन्तः इति रूपम् आश्रित्य तत्र भेदः भवति. बालिका हसितवती, बालिका हसिता इति द्वयोः प्रयोगमपि साधुः एव. बालिका हसितवती, बालिका हसिता. अत्र बालः वनं गतवान्, अत्र बालः गतवान्, बालः गतः, वनं गतम्. अत्र पश्यन्तु, बालः वनं गतवान्, बालौ वनं गतवन्तौ, बालाः वनं गतवन्तः इति साधु. यत्र बालः आश्रित्य गतवान् अस्ति तादृशं बालः वनं गतः, बालौ वनं गते, बालाः वनं गताः इति अपि रूपं शुद्धं. तादृशं बालेन वनं गतं, बालेन वनानि गतानि. सो अत्र गतवान् इत्यस्य विशेषणं कर्ता एव, किन्तु गतः इति क प्रत्ययः अस्ति चेत् इट् केन् बि एदर् विशेषणं टु कर्ता as well as कर्म. शुद्धं वा? इदानीम् अवगतं वा? अस्तु. सो तदाश्रित्य एव अत्रापि भवति. सो अत्र क्रियाद्वयं, one is ज्ञापकक्रिया and other is ज्ञाप्यक्रिया. सो examples we have seen earlier in संक्षेपरामायणं. चित्रकूटे गते रामे, चित्रकूटं गते रामे, बहुषु स्थानेषु तत्र संक्षेपरामायणे आगच्छति. चित्रकूटं गते रामे, when Rama went to चित्रकूटं this happened इति गते रामे इति सप्तमी प्रयोगः अत्र त प्रत्ययरूपेण अस्ति. अतः कर्तृपदस्य विशेषणरूपेण अत्र सति सप्तमी प्रयोगः दृश्यते. देन् भजगोविन्दं वयं जानीमः, सम्प्राप्ते सन्निहिते काले. सो when the appropriate time has, the सन्निहितः कालः has come, नहि नहि रक्षति डुकृन् करणे, तादृशम्. अत्र सम्प्राप्ते सन्निहिते काले. अत्र पश्यन्तु, सम्प्राप्ते सन्निहिते काले इति सन्निहिते काले. अत्र सम्प्राप्ते इति क्रिया, तस्य विशेषणं काले, तस्य विशेष्यद्वयमस्ति. सन्निहिते काले, कीदृशे काले? सन्निहिते काले. सो द आश्रय शब्द कैन बी मोर बिकॉज डिपेंडिंग अपॉन द विशेषण विशेष्य वी नो. इलः मेघः, उन्नतः उन्नतः वृक्षः, विशेषण विशेष्यभावं वयं जानीमः. ओन्ली वन विशेषण has to be there इति नियमः नास्ति. सो किं भवति? सम्प्राप्ते इत्यस्य आश्रय शब्दः काले, तस्य विशेषणमस्ति सन्निहिते. सो द्वयोः अपि सप्तमी प्रयोगः क्रियते. सम्प्राप्ते सन्निहिते काले, नहि नहि रक्षति डुकृन् करणे इति. सो दे कैन बी मोर देन वन वर्ड. सो सति सप्तमी इत्युक्ते निश्चयेन ज्ञातव्यं क्रियाद्वयं, ज्ञापकक्रिया ज्ञाप्यक्रिया. ज्ञापकक्रियायाः सप्तमी प्रयोगः क्रियते, तस्य आश्रयशब्दस्य अपि सप्तमी प्रयोगः क्रियते विशेषणविशेष्यभावम् अनुसृत्य. सो डिपेंडिंग अपॉन द प्रत्यय इट कैन बी कर्ता और कर्म, वट एवर इट कैन बी. It can also have more than one विशेष्य. इदानीं वयं कोष्टकं पश्यामः. सो वयं जानीमः अस् धातोः रूपाणि. तस्य सप्तमी सन्. अस् धातोः शत्रुप्रत्ययरूपं किं? कोऽपि जानन्ति वा? सन् सति सत्. सन् सति सतः. सन्तौ सन्तः सन्तः. सन् सन्तौ सन्तः, तस्य सप्तमी प्रयोगं सति सतोः सत्सु. So this sati is used frequently, implied in saptami prayoga. In sati saptami, this sati is adhyahritam. So when this was happening, iti sati is a prayogam adhyahritam eva bhavati. So as dhatoho pratama ekavachanam asti san santau santaha, tasya saptami asti sati sato satsu. So idanim पुल्लिंगे नपुंसकलिंगे रूपं समानं भवति सति सतोः सत्सु इति.
स्त्रीलिङ्गे सत्यां सत्योः सतीषु इति भवति. So this is inherent. This is implied in all sentence. So to make it so to understand Sati Saptami very easily, we use this phrase. By just saying Sati or Satyam, we understand easily that a Saptami Prayoga is done. In the beginning stage, it is very easy to use this. So it gives some clarity. So it gives some, it helps us to understand the sentence better. Pitari Gatavati Sati Putraha Pratyagachati. Tadrusham Bhavati Atra. So, पुल्लिंगे नपुंसकलिंगे सती सतोः सत्सु स्त्रीलिंगे सत्यां सत्योः सतीषु इति भवति. So this sati saptami prayoga can be applied using these pratyas, either ta pratyaya, tavatu, shatru or shanach. So it can be used in all the four cases. So pratyekasya api koshtakam saptami prayoga saptami vibhakti rupam kim iti asmaभिः ज्ञातव्यमेव. So इदानीं त प्रत्ययस्य प्रथमा एकरूपं किम् एकवचनरूपं किं प्रीता महोदय? पुल्लिङ्गे पुल्लिङ्गे गतः रामः रामवत् रामशब्दः गतौ गतः गताः गतः गतौ गताः सप्तमी रूपम् अस्ति गते गतोः गतेषु गते गतोः गतेषु रामयोः रामेषु इति रामशब्दवत् एव भवति. इदानीं सुधा महोदय स्त्रीलिङ्गे कीदृशं भवति? सीता गतः गतः गता गतं गता सीतावत् गता सीतावत् गता गता गते गताः. सत्यं. सो गता गते गताः कतां गते गताः इति तस्य सप्तमीरूपमस्ति गतायां गतयोः गतासु इति रूपं भवति. सो एतत् त प्रत्ययरूपे. So it can be remembered the pratyaya can be a visheshanam to kartrupadam as well as kriyapadam. So we have to look carefully for the ashraya shabda and then only decide. Next idanim tavatu pratyaya. Lakshmi Mahodaya bhavati prathama ekavachanam vadatu tavatu pratyayasya. Gatavan gatav I don't know gatavantau is Gatavantah गतवन्तः गतवान् गतवन्तौ गतवन्तः तस्य सप्तमी रूपमस्ति गतवती गतवतोः गतवत्सु. तस्य सप्तमी अस्ति गतवती गतवतोः गतवत्सु इति. इदानीं हर्षा महोदय स्त्रीलिङ्गे रूपं किम्? गतवती दीर्घ गतवती गतवत्यो गतवतीः गतवत्यः गतवत्यः नदी शब्दवत् भवति. गतवती गतवत्यौ गतवत्यः. अत्र पुल्लिङ्गे भवत् शब्दवत् भवान् भवन्तौ भवन्तः इति तादृशं. तस्य गतवती गतवत्यौ गतवत्यः इत्यस्य सप्तमी रूपमस्ति गतवत्यां गतवत्योः गतवतीषु इति. क्लेशः अस्ति वा अत्र किमपि? So if you try to remember from the beginning, it will stay in our mind. So atra koshtake pashyamah chet sarvam atra bhavati eva. पठन् पठन्तौ इति शत्रु प्रत्ययस्य रूपं त प्रत्ययस्य रूपम् अत्र नास्ति. अहं योजयिष्यामि. इदानीं शत्रुप्रत्ययस्य प्रथमा एकवचनं किं राजश्री महोदय? शत्रुप्रत्ययं which word? वन्दमा गम् धातोः शत्रुप्रत्ययस्य प्रथमा एकवचनं किं? गच्छन् गच्छन्तौ गच्छन्तः. गच्छन् गच्छन्तौ गच्छन्तः. तस्य सप्तमी रूपं किं? गच्छन्ति गच्छन्तो गच्छन्तयोः गच्छतोः. गच्छति गच्छतोः गच्छत्सु. ओके. पठन् पठन्तौ पठन्तः पठति पठतोः पठत्सु. ओके. भवत् शब्दवदेव भवान् भवन्तौ भवन्तः तादृशमेव भवति. सो अत्र किं भवति? गच्छति तत्र रूपे क्लेशः भवितुम् अर्हति. इट् लुक्स् लैक् अ प्रथमा
लट् लकार प्रथमा एकवचनरूपं किन्तु काण्टेक्स्ट् प्रसङ्गम् अनुसृत्य एव अस्माभिः निश्चयं करणीयम् अत्र शत्रुप्रत्ययः वा किम् इति रामः गच्छति इत्युक्ते can be either लट् लकारस्य प्रथमा एकवचनं or can be सप्तमी रूपम् of शत्रु so अत्र गच्छति गच्छतोः गच्छत्सु इति भवति रूपम् इदानीं रुक्मिणी महोदय स्त्रीलिङ्गे शत्रुप्रत्ययस्य प्रथमा एकवचनं किं प्रथमा विभक्त्यां किं म्यूट् मध्ये अस्ति महोदय म्यूटेड् युर् म्यूटेड् गच्छन्त्यां गच्छन् प्रथमायां ओ प्रथमा गच्छन्ति गच्छति गच्छन्ति गच्छन्ति गच्छन्तौ गच्छन्ति गच्छन्त्यौ गच्छन्ति गच्छत्यौ गच्छन्त्यः पठन्ति पठन्त्यौ पठन्त्यः तादृशमेव गच्छन्ति गच्छन्त्यौ गच्छन्त्यः तस्य सप्तमी एकवचनं पठन्त्यां पठन्त्योः पठन्तीषु सो गच्छन्त्यां गच्छन्त्योः गच्छन्तीषु इदानीं अखिला महोदय तादृशं सति सप्तमी प्रयोगे वयं शानच् प्रत्ययस्य अपि उपयोगं कर्तुं शक्नुमः वन्दमाने प्रथमा will be वन्दमानः वन्दमानौ वन्दमानाः सप्तमी will be वन्दमाने वन्दमानयोः वन्दमानेषु वन्दमानेषु सत्यं इदानीं हर्षा महोदय आम् वन्दमाना स्त्रीलिङ्गे वन्दमाना वन्दमान्यो वन्दमाने सीता सीता शब्दवत् सीता शब्दवत् सो सीता सीते वन्दमाने वन्दमानाः and सप्तमी वन्दमानायां वन्दमानयोः वन्दमानासु so so it can be the pratyayas can be ka kavatu shatru and shanach so these are the pratyayas which are used in the sati saptami prayoga so it should be a subantam right so that's why it naturally comes with these pratyayas because yadyapi saptami prayogah kriyate ityukte tatra nishchayena subantam eva so subantatvam yatra asti tadeva vayam swikartum shaknumah atah atra त अथवा तवतु शत्रु अथवा शानच् तस्य प्रयोगमेव क्रियते सो क्रिया इफ् यु कम् अक्रास् पठति आर् सम्थिङ्ग् आल्सो पठति इति अस्ति चेत् तस्य सति सप्तमी प्रयोगं करणीयं चेत् यु गो फार् शत्रु अण्ड् शानच् पठितवान् इति भूतकाले अस्ति चेत् वि गो फार् एल् तवतु आर् त प्रत्यय स्पष्टं वा सो कालम् अनुसृत्य वयं तवतु त अथवा शत्रु शानच् तस्य उपयोगं कुर्मः सप्तमी प्रयोगं कृत्वा so this is an expression which is very familiar, which is very popular in Sanskritam. This is something very unique to Sanskritam. अस्तु वयं किञ्चित् अभ्यासं कुर्मः तदा एव मनसि तिष्ठति किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु रोहिणी महोदय अस्ति वा महोदय नमस्ते नमस्ते प्रथमं वाक्यं पठतु तस्य परिवर्तनमपि करोतु बालक पठति माता पीता सो अत्र एतानि वाक्यानि मया सेलं संस्कृतभारत्याः अभ्यासपत्रात् स्वीकृतं तदपि अहं प्रेषयिष्यामि तत्र सेलं संस्कृतभारत्याः अभ्यासपत्रेषु एव एतत् स्वीकृतमस्ति इदानीं पठतु काले पतति इति लट्लकाररूपम् अस्ति
लट्लकारः इत्युक्ते वर्तमानकालं सूचयति. सो अत्र कः प्रत्ययः वर्तमानकालं सूचयति तदेव स्वीकरणीयं. सो पट् इति परस्मैपदी धातु. सो वि गो फार् शत्रु. शत्रु. So, बालः सो अत्र ज्ञापकक्रिया प्रथमं ज्ञापकक्रिया किं प्रथमम् एतत् करोतु. यदा तदा उपयुज्य वाक्यनिर्माणं करोतु. यदा तदा. So this yada part indicates the ज्ञापक क्रिया, the one which is associated with the correlative yada. So यदा पिता आगतवान् तदा पुत्रः वनं गतवान् इति स्वीकरोतु. So this yada part, wherever this yada part is there, that indicates the ज्ञापक क्रिया. So प्रथमं यदा तदा उपयुज्य वाक्यनिर्माणं कुर्वन्तु. तदनन्तरं ज्ञापकक्रिया किं, ज्ञाप्यक्रिया किम् इति उक्त्वा तदनन्तरं सतिसप्तमी प्रयोगं कुर्वन्तु. तदा माता बीता. माता कदा बीता? यदा बालकः पतति तदा माता बीता. उत्तमं. यदा बालः पतति तदा माता बीता. सो ज्ञापकक्रिया किं? पतति पतनं. पतनम् इति ज्ञापकक्रिया. ज्ञाप्यक्रिया अस्ति भयं. ज्ञापकक्रिया भयम् अस्ति. इदानीं सतिसप्तमी प्रयोगं करोतु. सो पतति इति वर्तमानकालः खलु. So what pratyaya you should choose? There are 4 pratyayas. Tavatu ta shatru shanaj. Shatru. इदानीं शत्रु प्रत्यये तस्य सप्तमी रूपं किं? पदन् पदन्तौ पदन्तः. तस्य सप्तमी किं? कोष्टकं पश्यतु. पतति. पतति एव. तत्रापि पतति एव. गच्छति. गच्छन् गच्छन्तौ गच्छन्तः. गच्छति गच्छतोः गच्छत्सु. तस्य सप्तमी रूपम् अस्ति गच्छति. सो भेदः नास्ति. पतति इति एव तिष्ठति. तस्य शत्रुप्रत्ययस्य एकवचनं पतति एव. बाले पतति माता बीता. बाले पतति सति माता बीता. सो आरम्भकाले सति इत्यस्य अपि प्रयोगं कुर्वन्तु. तदा स्पष्टं भवति. इदानीम् अत्र बालः पतितः. इदानीं किं भवति? पतति इति निष्कास्य पतितः. एतत् शुद्धं वा? बालः पतितः. पतिते माता बीता. बाले पतिते सति माता बीता. उत्तमम्. उत्तमम्. इदानीं रीता महोदय. गोपिकाः स्मरन्त्यः कृष्णः आगतः एव. सो यदा योजयामि, यदा गोपिकाः स्मरन्त्यः तदा कृष्णः आगतः एव. तो ज्ञापकक्रिया स्मरन्त्यः. स्मरणं. स्मरणं. ज्ञापकक्रिया स्मरणं. स्मरणं. सो गोपिकासु स्मरन्त्यः. तस्य प्रथम एकवचनमपि वदतु प्रत्ययस्य. स्मरन्ति स्मरन्ति स्मरन्त्यौ स्मरन्त्यः. तो शत्रुप्रत्यये अस्ति. सप्तमी विभक्ति स्मरन्त्यां स्मरन्त्यौ स्मरन्त्यां स्मरन्त्यां स्मरन्त्योः
स्मरन्त्योः स्मरन्ति तासु स्मरन्ति नदीषु नदीषु स्मरन्तीषु so गोपिकासु स्मरन्तीषु कृष्णः आगतः एव गोपिकासु स्मरन्तीषु सतीषु कृष्णः आगतः एव सतीषु सो गोपिकाः स्मरितवत्यः इति अस्ति चेत् स्मृतवती क्षम्यतां स्मृतवत्यौ स्मृतवत्यः किं भवति तदा तवतु प्रत्यये अस्ति that means गोपिका यास रमा चिन्ता नास्ति अत्र कोष्टकं पश्यन्तु गोपिकासु गतवतीषु means स्मरन्तीषु स्मृतवती स्मृतवती नदीवत् नदीषु स्मरतीषु स्मृतवतीषु स्मृतवत्यौ स्मृतवत्यः स्मृतवत्यां स्मृतवत्योः स्मृतवतीषु स्मृतवतीषु नाट् स्मर्तवतीषु स्मृत अत्र पश्यामः किं भवति इति स्मृतवती स्मृतवान् स्मृतवती स्मृतवत्यां स्मृतवत्योः स्मृतवतीषु सो गोपिकासु स्मृतवतीषु सतीषु कृष्णः आगतवान् आगतः एव तत्र आगतवान् इति अपि सम्यक् एव आगतः अपि साधुः एव आगतवान् इत्यपि साधुः एव द्वयोः अपि कर्ता कृष्णः एव स्पष्टं वा अत्र सुधामगुते द्रौपदी आह्वयन्ती श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् यदा द्रौपदी आह्वयन्ती तदा श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् सो द्रौपद्यां ज्ञापकक्रिया इस् दट् आह्वयन्ति आह्वानम् अनुग्रहणम् इस् द ज्ञाप्यक्रिया ज्ञाप्यक्रिया आह्वयन्ति द्रौपदी आह्वयन्ति आह्वयन्ति then it will be आह्वयन्त्यां द्रौपद्याम् आह्वयन्त्यां सत्यां then श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् उत्तमम् अत्र इदानीं द्रौपदी आहूतवती इति अस्ति चेत् आहूतवती then आहूतवत्याम् आहूतवती that is तवतु द्रौपदी आहूतवती आहूतवती ahutavati even that becomes ahutavatyam
आहूतवत्याम् आहूतवत्याम् द्रौपद्याम् आहूतवत्याम् श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् अक्षयवस्त्रम् अनुगृहीतवान् उत्तमम् Mahodaya, हा this Ahvayanti is what form? I didn't get it. आह्वयन्ति आह्वयन्त्यौ आह्वयन्त्यः What form is? I'm getting confused. Shatru. What form is Ahvayanti? शत्रु शत्रु प्रत्यय आह्वयति इति प्रथमा लट्लकारस्य प्रथमा एकवचनम् आह्वयति रामः आह्वयति द्रौपदी आह्वयन्ती अस्ति इत्युक्ते अत्र शत्रु Okay. लक्ष्मी Mahodaya, Ahvayanti, if it is the form, then what is it? आहूतः आहूता आहूतम् इति भवति इति चिन्तयामि पश्यामः सो अत्र ह्वे इति धातु सो अत्र सकर्मकधातुः सो इट् केन् बि विशेषणम् ओन्लि टु कर्मपदम् अत्र द्रौपद्याः विशेषणरूपेण भवितुं नार्हति अवगतं वा किमर्थम् अत्र सकर्मकधातुः कर्मपदमस्ति चेत् त प्रत्यय सर्वदा कर्मपदस्य एव विशेषणत्वेन भवति द्रौपदी कृष्णम् आहूतवती द्रौपद्या कृष्णः आहूतः इति एव भवति कृदन्ते आहुता कृष्णः आहूतः ओ कृष्ण सो कर्मपदस्य विशेषणं खलु पूतः पूता आह्वयन्ति इति शत्रु आह्वयन् इति शत्रु पुल्लिङ्गे त प्रत्यय आहूतवान् आहूतवती आहूतः आहूता आहूतम् आह्वयन् आह्वयन्ति इति तस्य रूपं सो सकर्मकधातुः तस्सो अत्र द्रौपद्याः विशेषणरूपेण न भवति अत्र न भवति सो किं भवति द्रौपदी कृष्णम् आहूतवती द्रौपद्या कृष्णः आहूतः इति सो वी कैन मेक इट अ डिफरेंट सेंटेंस कोऽपि वक्तुं शक्नोति वा लक्ष्मी महोदय वदति वा वदतु इदानीं त प्रत्यय उपयुज्य तस्य परिवर्तनं करोतु द्रौपदी कृष्णम् आह्वयन्ति तस्य so what will be the how will you rephrase the sentence when you use ta pratyaya कोष्टकं दृष्टामि वा मम पश्यतु आहूतः so this one I should change it in saptami no I am asking just the first sentence include the karma padam krishna and convert to a ta pratyaya sentence so this one you told like I don't know कोऽपि वक्तुम् इच्छन्ति वा तस्य परिवर्तनं I'll try Mahodaya. द्रौपद्या आहुता Krishnaha ahutah. द्रौपद्या कृष्णः आहूतः द्रौपद्या कृष्णः आहूतः so you cannot say द्रौपद्या either आहूतं or द्रौपद्या कृष्णः आहूतः इत्येव भवति अवगतं वा तस्य परिवर्तनं कुर्मः चेत् either भावे or एतादृशं भवति कर्मणि so it can never be a विशेषणं to द्रौपद्या so द्रौपद्या if Krishna itself is not there आहूतम् so भावे प्रत्ययः भवति कर्मपदं नास्ति चेत् it will take the भावे form कर्मपदम् अस्ति चेत् कर्मपदस्य लिङ्गम् अनुसृत्य रूपं भवति अत्र कृष्णः इति अस्ति द्रौपद्या रुक्मिणी आहूता द्रौपद्या मित्रम् आहूतम् इति कर्मपदम् अनुसृत्य तत्र रूपं भवति कर्मपदमेव नास्ति चेत् आहूतं Draupadya Krishnam Agutam is not possible. no
द्रौपद्या कृष्णः आहूतः. सो कर्तरिप्रयोगे कृष्णः प्रथमाविभक्ति भवति खलु. कृष्णं बिकम्स् कृष्णः. द्रौपदी कृष्णम् आहूतवती अथवा द्रौपद्या कृष्णः आहूतः इति एव भवति. सो इदानीं चिन्तयन्तु वाट् विल् बि द सति सप्तमी प्रयोग फॉर द सेंटेंस. So we should use the Saptami. ज्ञापकक्रिया किम्? आहूतः. आहूतः. तस्य आश्रयशब्दः कः? आहूतः इत्यस्य सत्यं. Only Krishna and Ahutaha will go to Saptami. Draupadi will be same in Tritiya eva. Draupadiya. Is this because the sentence is in Ahvayanti? It is Shatru? No. It has no connection between the Ahvayanti and this. Since there was a prashna regarding the Sta Pratyaya, I brought this concept. It's not necessary because Ahvayanti is Latlakara, which indicates Vartamana Kala. So you will go for the Saptami Ekavachanam of Shatru. I'm just converting the the pratyayas to make you familiarize with all the rupas of the Tavatu and other. Understood, Bhagini. Yeah. Vadatu? So we are using the Krishna there because Kve Dhatu is Sakarmaka. Okay. It has to have a it has to have a karma padam. It is not that it has to have a karma padam, otherwise it will be having Draupatya Ahutam Bhave. Either it will be Bhave or it will be Karmani. The Sakarmaka Dhatu will have only these two forms. Either in the absence of karma padam, it will take Bhave Rupam. Because it is in Karmani, karma is given importance. And karma takes the Sati part. Sati Rupam. Satyam. So that is why I keep saying we have to find the Jnapaka Kriya and the Ashraya Shabda of the Jnapaka Kriya. Atra Draupadi Ahvayanti ityasya Jnapaka Kriya Ahvayanti tasya Ahvayanti Shabdasya Ashraya Padamasti Draupadi. किंतु अत्र ज्ञापकक्रिया अस्ति आहूतः तस्य आश्रयशब्दः द्रौपदी नास्ति कृष्णः. सो आश्रयशब्दः कः इति निर्णयितव्यं. तदनन्तरमेव तस्य सप्तमी परिवर्तनं करणीयं. बिकास् इट्स् प्योर् विशेषण विशेष्य भावः. सो द आह्वयन्ति चेञ्जस् अकार्डिङ्ग् टु द कर्ता. हियर् आहूतः चेञ्जस् अकार्डिङ्ग् टु द कृष्ण कर्म. सो द्रौपद्या रुक्मिणी आहूता, द्रौपद्या मित्रम् आहूतम्. द्रौपदी आह्वयन्ति, रामः आहूतवान्, आह्वयन् इति भवति. So it's simply look at the Jnapaka Kriya and identify the Ashraya Shabda and convert both and the associated Visheshyas. That's all. So atra pratama vakyasya kim bhavati? Draupadyam ahvayantyam satya Krishnah akshaya vastram anugrihitavan. Idanim dvitiya वाक्यस्य किं भवति? द्रौपद्या कृष्णे आहूते सति श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् इति भवति. First one, could you repeat Draupadi Ahvayanti? That one in Sati Saptami will be Draupadyam Ahvayantyam Satyam. So Ahvayanti ityasya Saptami ekavachanam kim? Okay. शत्रु प्रत्ययस्य सप्तमी एकवचनं गच्छन्त्यां. सो आह्वयन्त्यां सत्यां. अस्तु. सो द्रौपद्याम् आह्वयन्त्यां सत्यां कृष्णः अक्षयवस्त्रम् अनुगृहीतवान्. इदानीं द्रौपद्या कृष्णः आहूतः इत्यस्ति चेत् द्रौपद्या कृष्णे आहूते सति अत्र लिङ्गस्य अपि परिवर्तनं भवति. तदा श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् इति भवति. Bhagavadev, if the Krishna is not there, then it will take the Bhagavad. तदा कृष्ण द्रौपद्या आहूतम् इति एव भवति. द्रौपद्या आहूते सति द्रौपद्या आहूते श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान्. तस्य
किमपि विशेषणं नास्ति अत्र भावे प्रयोगः अस्ति चेत् अत्र क्रियायाः प्राधान्यमेव भवति न तु कर्मपदस्य अथवा क्रियापदस्य सो द्रौपदी आह्वयन्ति सो अत्र पश्यन्तु द्रौपद्या कृष्णः आहूतः द्रौपद्या रुक्मिणी आहूता द्रौपद्या आहूतम् So Mahoday, so for Sakamaka Dhatuhu, when the Nyapaka Kriya is in the Tapratyaya form, the second the karta from the second component should be the to get the Sati Saptami Prayoga. मया न अवगतं महोदय किं भवती उक्तं So no, so when there's a Sakarmaka Dhatuhu, or like the Kwe Dhatuhu, and then there is no Vidya Vibhakti in the first sentence, in the Nyapaka Kriya associated sentence, then you have to take the other Prathama Vibhakti, like the Krishna, and then make that as this Saptami Prayoga, right? No, इदानीं अत्र द्रौपदी सो द्रौपद्या आहूतम् इति भवति किमपि कर्मपदं नास्ति चेत् किं भवति द्रौपदी आहूतवती Yeah. So the Draupadya ahute Krishnaha Akshaya Vastra. आम् द्रौपद्या आहूते श्रीकृष्णः अक्षयवस्त्रम् अनुगृहीतवान् तदेव सो अत्र आहूतः इत्यस्य विशेषणं कृष्णः सो कृष्णस्य अपि सप्तमी प्रयोगः क्रियते अत्र आहूतवती इत्यस्य विशेषणं द्रौपदी सो द्रौपद्याम् आहूतवत्याम् इति भवति किन्तु अत्र द्रौपद्या आहूतम् इति भावे रूपम् अस्ति भावे रूपं चेत् नैदर विशेषणं टु कर्म और कर्ता इट्स् अ क्रियायाः भावः एव सो इट्स् नाट् अ विशेषणं टु so no need to worry about the visheshanam atra Okay, so you just say the Saptami Vibhakti. Draupatya ahute Shri Krishnah akshaya vastram anugruhitavan iti bhavati. Okay, astu avagatam Kshamyatam Mahoday. It's a bhavat rupam, right? Ahuta is a so ahuti or ahuti? Kutra tavatu pratyaya rupeva. Okay, ta pratyaya gate. No, ta pratyaya gate is le. That's why ahute, right? Ahutaha ahute. Right. Aham visrutmati. It's an tavatu. Draupatya Krishne ahute. Ahute, right? Iti bhavati. Bhavatyaः अवसरः एव पठतु. मम अवसरः वदतु यदा भक्ताः स्मरन्तः आसन् तदा विष्णुः आगतः एतत् शत्रु बहुवचनम् अस्ति भक्तासु स्मरन्तः इति अस्ति खलु तस्य लिङ्गं किम् पुल्लिङ्गः पुल्लिङ्गः चेत् भक्तः भक्ते इति रामेषु भक्तेषु स्मरत्सु सत्सु विष्णुः आगतः महोदये यदि अहं कर्मणि करणीयं चेत् भक्ताः कृष्णः स्मरतः सति विष्णुः आगतः भक्ताः विष्णुं स्मरन्तः आसन् तदा विष्णुः आगतः it's not necessary that you have to add a karma padam everywhere
Just for No, the no, sake if of I say, if I do it in Karmani, then Bhaktaha Vishnuhu Smarataha. Is that correct? I'm asking. no, you have to change the sentence. No, bhaktaha iti na bhavati. Bhaktya, With a school. Bhakte, Bhaktebihi. Bhaktebihi, Hmm. Bhaktebihi, Bhakta. Krishnaha Smarataha. Bhaktaihi. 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 Bhaktaihi Vishnuhu. Bhaktaihi, Vishnuhu Smarataha. Sati only will come. Vishnuhu Smarataha. That Tadrusham Karaniyam Chet, you have to convert to Latlakara and then you have to try. So atrapi ahvayantyam atra ahute iti eva vayam चिन्तितवन्तः खलु भक्तैः विष्णुः स्मृतः खलु भक्तैः विष्णुः स्मृतः तदा विष्णुः आगतवान् इदानीं किं भवति भक्ताः विष्णुं स्मरन्ति So if you want to try the Sati Saptami Prayoga, it will be either Ta or mostly if you convert to Karmani, it will be Ta only. Okay. If you want to try the other Prayoga Rupam, then it will go to Asmarat, either Smritavan, Smritavati or Tadrushma, Apatat, Apatatam, Apatan, Eva Rupam Bhavati. So Kim Bhavati Bhaktaihi Vishnuhu Smritaha, Vishnuhu Agataha. So Kim Bhavati Bhaktaihi Vishnau Smrite Vishnuhu Agataha इति भवति तदा तदा तस्य रूपं किं भवति तस्य आश्रयशब्दस्य विष्णुशब्दस्य सप्तमी प्रयोगं करणीयम् अस्तु इदानीं तस्य वचनं एतस्य वचनं किं भक्तेषु स्मरत्सु सत्सु आसन् विष्णुः आगतः आसन् इति न आवश्यकं तदर्थमेव वि यूस् सत् हर्षानुभूति पिता गतः शिशुः रुदितवान् यदा पिता गतः शिशुः तदा शिशुः रुदितवान् so गतः is a ज्ञाप्य क्रिया ज्ञापक ज्ञापयति so ज्ञापयति is the niche प्रयोगं ज्ञापयति that which indicates so ज्ञापयति so ज्ञापक क्रिया so it's गते सप्तमी will be पिता is पितरी गते शिशुः रुदितवान् पितरी गते शिशुः रुदितवान् पितरी गते सति शिशुः रुदितवान् सो अत्र गतः इति शब्दस्य आश्रयक्रिया कः पिता पिता सो किमर्थम् अत्र कर्तृपदस्य रूपम् अस्ति गतः इति क्तप्रत्ययः खलु किमर्थं तत्र कर्तृप्रत्ययस्य क्षम्यतां कर्तृपदस्य विशेषणरूपेण अत्र क्तप्रत्ययः अस्ति पिता गतवान् अस्ति अत्र गतः इति कीदृशः धातुः गम धातु गत्यर्थक धातुः गत्यर्थकः धातुः अतः एव कर्तृपदस्य प्रयोजनम् अस्ति अत्र रूपम् अस्ति पिता लिखितवान् लिखितः इति शुद्धं वा पिता लिखितः इति शुद्धं वा न लिखितवान् किमर्थं इट्स् नाट् अ गत्यर्थक धातु अत्र लिखितः इति साधुः नास्ति इट्स् नाट् अत्र गतः इति गतः पतितः इत्यादि रूपं शुद्धं किन्तु पिता लिखितः इति रूपं शुद्धं नास्ति किमर्थम् अत्र गत्यर्थकधातुः नास्ति इदानीं पिता गतवान् शिशुः रुदितवान् तस्य एकं परिवर्तनं करोतु ओके सो गतवान् शब्दस्य सप्तमी विभक्ति गतवान् गतवत् शब्द सो गतवत्
गतवती पितरी गतवती शिशुः रुदितवान् सो पितरी गति सति शिशुः रुदितवान् पितरी गतवती सती शिशुः रुदितवान् तवतु पितरी गतवती सती शिशुः रुदितवान् उत्तमम् इदानीं राजश्री महोदय Which one? रामः जातः दशरथः मुदितवान् यदा रामः जातः तदा दशरथः मुदितवान् जातः स्थ प्रत्यय so ज्ञापक क्रिया is जातः जातः जातरी जातरीय जातः गतः गते रामशब्दवत् भवति जात जातः जातौ जाताः रामः रामौ रामाः रामे रामयोः रामेषु रामे जाते सति दशरथः मुदितवान् उत्तमं रामे जाते सति दशरथः मुदितवान् अत्र किमर्थम् अत्र जातः इत्यस्य आश्रयपदः कः कर्मकः धातु अकर्मकधातुः सो रामः इति भवति रामः इति तस्य आश्रयशब्दः भवति सो तस्य सप्तमीप्रयोगः अत्र क्रियते इदानीं तस्य तवतु प्रत्ययम् उपयुज्य परिवर्तनं करोतु रामः जातवान् रामः जातवान् दशरथः मुदितवान् जातवान् रामे जातवती जातवती इज जातवती रामे जातवती सती सती दशरथः मुदितवान् उत्तमम् रुक्मिणी महोदय यदा यदा अर्चकः पूजयन् आसीत् तदा वाद्यघोषः श्रुतः सो यदा अर्चकः पूजयन् आसीत् पूजनं is the ज्ञापक क्रिया पूजयन् आसीत् तत् शत्रु प्रत्यय पूजयति अर्चके पूजयति सति तदा वाद्यघोषः श्रुतः अर्चके पूजयति सति वाद्यघोषः श्रुतः इदानीं तवतु उपयुज्य वदतु तवतु अर्चकः पूजितवान् आसीत् सो अर्चके पूजितवान् पूजितवती सति तदा वाद्यघोषः श्रुतः उत्तमम् अर्चके पूजयति सति वाद्यघोषः श्रुतः उत्तमं रोहिणी महोदय नागराजः खसितवान् नागवेणी दृष्टवती यदा नागराजः हसितवान् तदा नागवेणी दृष्टवती सो नागराजे हसितवती सति नागवेणी दृष्टवती नागराजे हसितवती सति नागवेणी दृष्टवती इदानीं त प्रत्यये उपयुज्य वदतु नागराजः हसितः उत्तमं किमर्थं किमर्थम् अकर्मकधातुः हसति इति अकर्मकधातुः सो अत्र कर्तृपदस्य विशेषणत्वेन उपयोक्तुं शक्यते सो नागराजः हसितः नागवेणी दृष्टवती इदानीं सप्तमी प्रयोगं करोतु
नागराजः हसिते नागराजे नागराजे हसिते नागवेणी दृष्टवती। उत्तमं। नागराजे हसिते नागवेणी दृष्टवती। उत्तमम्। इदानीम् अखिला महोदय। सर्वे पानकं पिबन्तः श्रान्तिः निर्गता। यदा सर्वे पानकं पिबन्तः तदा श्रान्तिः निर्गता। अत्र पिबन्तः इति ज्ञापकक्रिया, निर्गता इति ज्ञाप्यक्रिया। सर्वे पानकं पिबन्तः. So this is in सर्वे सर्वा सर्वे सर्वः सर्वौ सर्वे सर्वः सर्वौ सर्वे. So this is in बहुवचनम. सर्वे only in sati saptami. अत्र शत्रुपते खलु शत्रुपते तस्य आश्रयशब्दः कः पानकं वा सर्वे वा सर्वे. इदानीं परिवर्तनं करोतु सर्वे पिबन्तः. सर्वे पिबन्तः इदानीं सप्तमी प्रयोगं करोतु I am thinking what is the saptami form for सर्वे महोदय. सर्वः रामशब्दवत् एव भवति खलु विषु. सर्वः सर्वौ सर्वे सर्वं सर्वौ सर्वान्. Oh, this is in bahuvachanam. Okay, rame ramayoho rameshu. So sarveshu. सर्वेषु. Got it, Mahoday. Sarveshu Panakam. We'll go back to the sentence of सर्वेषु सर्वेषु पानकं पिबन्तः will be पिबन्ति पिबन्तः पिबन्ति पिबत्सु पिबत्सु सत्सु सर्वेषु पानकं सर्वेषु पानकं पिबत्सु सत्सु श्रान्तिः निर्गता. सर्वेषु पानकं पिबत्सु सत्सु श्रान्तिः निर्गता. उत्तमम्. इदानीं तस्य कर्तरि तवतु प्रत्ययस्य रूपं परिवर्तनं करोतु. सर्वे तवतु. Okay, tavatu is पीतवान् pibati, right? Pibati. So pitavan, pitavantau, pitavantah. सर्वे पानकं पीतवन्तः श्रान्तिः निर्गता. So sarve पानकं पीतवन्तः. So this is again सर्वेषु पानकं पीतवन्तः will be पीतवान् पीतवती पीतवतोः पीतवत्सु. सर्वेषु पानकं पीतवत्सु श्रान्तिः निर्गता. उत्तमम्. सर्वेषु पानकं पीतवत्सु सत्सु श्रान्तिः निर्गता. उत्तमम्. इदानीं त प्रत्यये उपयुज्य तस्य परिवर्तनं करोतु. सर्वे पानकं पीतवन्तः तस्य परिवर्तनं त प्रत्ययरूपे करोतु.
सर्वः पानकं पीतम्. एकनिमिषं. सर्वे पानकं पीतवन्तः. तस्य कर्मणि रूपं किम्? सर्वः प्रथमा किं भवति? कर्मणि प्रयोगः. This will be third vibhakti. So sarvaha. What is the third vibhakti rupakam? रामौ रामाण रामेण रामाभ्यां रामैः. सर्वेण पानकं पीतम्. बहुवचने. सर्वैः पानकं पीतम्. उत्तमं. सर्वैः पानकं पीतम्. इदानीं परिवर्तनं करोतु. सर्वैः पानके पीते. उत्तमं. सर्वैः पानके पीते सति श्रान्तिः निर्गता. उत्तमं. So it depends upon the pratyaya we convert. सर्वेषु पानकं पिबत्सु सत्सु पिबत्सु सत्सु पिबत्सु सत्सु श्रान्तिः निर्गता. पीतवन्तः तव तु प्रत्ययः चेत् सर्वेषु पानकं पीतवत्सु सत्सु श्रान्तिः निर्गता. अथवा त प्रत्ययः अस्ति चेत् सर्वैः पानके पीते सति श्रान्तिः निर्गता. So they might ask, I don't think they will complicate by asking to convert these type of conversions at all, but it's better to understand this way. So we'll understand what is the ashraya shabda. Depending upon the ashraya shabda, we have to convert the padam gartru or karma padam to saptami rupam. So idanim atra pa dhatuhu sakarmaka dhatuhu. Idanim gataha ityadi धातुः गत्यर्थक धातुः अस्ति चेत् त प्रत्यय can be a विशेषणं to both also. So at that time we have to be extremely careful. Either akarmaka means it will be only to the विशेषणं to karta. Sakarmaka means it will be विशेषणं only to the karma padam. So if it is gatyarthaka, it can be विशेषणं to both. So it will have both the forms also. So what is the answer for the Mahodaya last line? Sarvaihi panakam pitam. Sarvaihi panake pite. Pite sati shrantihi nirgata. पीतः पीतं पीतौ पीते पीतानि तादृशमेव भवति. नपुंसकलिङ्गे पीते एव भवति. पुल्लिङ्गे नपुंसकलिङ्गे रूपं समानमेव भवति. Can you show that koshtakam, that sati satsu, that koshtakam one? सति सतोः सत्सु सत्यां सत्योः सतीषु इति धातोः सप्तमी रूपाणि पुल्लिङ्गे नपुंसकलिङ्गे स्त्रीलिङ्गे. त प्रत्ययः अस्ति चेत् गते गतोः गतेषु. स्त्रीलिङ्गे गतायां गतयोः गतासु. So tavatu chet gatavati. We have to if you remember the bhavat shabda and ikaranta shabda, Rama and Sita shabda, most of the shabdas are similar to Rama and Sita shabda. Then bhavat and nadi shabdavati bhavati. So we have to remember, recollect what pratyaya it is and then understand the pratama ekavachanam, then try to convert. Don't go directly to the saptami ekavachanam, it will be confusing. First come to the pratyaya, the pratama vibhakti rupam pratamam chintayantu. Gataha gatau gataha, then go to the saptami. Gate gatoho gateshu. Gatavati gatavan gatavantau gatavantaha. So like bhavat shabda, then go to bhavat bhavati bhavatoho bhavatsu. कक्षा मध्ये avagamanam asti Mahodaya, but then later on, so yeah, tadarthameham vakshyami pratamam chintayantu. So first finalize the pratyaya. Either it is ta, tavatu, shatru or shanach. Shanach is very easy, we know. We have confusion only with respect to ta pratyaya also, it is very easy. It is similar to Rama and Sita shabda. We have confusion only with tavatu and shatru. And that too, first remember the pratama vibhakti rupam. Gatavan, gatavantau, gatavantaha. Tad chintayitva, tad anantaram eva saptami gachantu. Krupaya. If you go directly to the saptami, you will definitely make mistake. अपि च तप्रत्यय विषये
karmani, we have to remember that. I mean, the ashraya pada. The ashraya pada is what? So if you even it's not necessary that you have to look for the, you have to understand this kartari, karmani and all. Just look for the ashraya shabda. Yeah. Yeah, it will make you it will make your job very easy. It's not necessary that you have to understand this karmaka, sakarmaka, etc. and all. Just look the visheshana, visheshya bhava and you can convert it. Yeah. Bhagavate, the first sentence I do not get it properly. Which one, Bhagavate? Balaga patati, mata dita. That is latlakara. Latlakara. So So latlakara अस्ति चेत् तद् किं सूचयति, कालं किं सूचयति? लट्लकारः किं सूचयति? वर्तमानकालमेव सूचयति. So there are 4 pratyayas given: the, tavatu, shatru and shanach. Among the 4, which pratyaya indicate the vartamana kala? Shatru and shanach. But being a parasmaipadi dhatu, we naturally go to shatru. So vandati iti asti chet, we'll go to shanach. So if it is patitavan atava apatat iti asti chet, we naturally go for the or tavatu. It's just based on the kala, that's all. Bhavishyat kale. भवितुम् अर्हति. भविष्यत् काले अपि भवति. भगवद्गीतायाम् अस्ति योत्स्यमानायाम् इति कुत्रापि आगतं खलु. Second chapter. Second chapter. योत्स्यमाना नवेक्ष्य तत्रापि योत्स्यमानान् इति भविष्यत् शानच्. So we generally we don't come across that bhavishyat shanach and all, but the yotsya. Yeah. Okay. The sya prayoga indicates that it is a bhavishyat. That makes a difference. So we have one example. Asmin stare eva Bhagavad Gita kakshayam patitam. Yotsyamānāyam iti atra agachati. Tatrapi bhavati. Kintu prayoge tadrisham we don't come across that prayoga very frequently. So one example for that. Oh yeah, it's totally unrelated. The niyamaha for in the Saptami Prayoga, Shu versus Su, there is a niyamaha, I forgot. Rasparami. That is called Sattvam. Shatvam, I think. Shatvam. So there is a simple rule. I too forgot that rule. Shatvam. Yeah. The rule is called Shatvam. Shatvam, okay. Like Natvam, we have the Shatvam. Okay. Shatvam, okay. So aham drishtva vakshyami. Ata so generally if you see दीर्घ स्वराः अस्ति चेत् शकारः भवति. दीर्घस्वराः ओके. दीर्घ अहं दृष्ट्वा वक्ष्यामि, किन्तु इदानीं ततः पूर्वं शकारात् पूर्वं प्रक्रियायां सकारः एव अस्ति. So prakriyayam we add only su. That su becomes shu because of the presence of ikara, dirgha ikara. Dirgha ikara or dirgha ekara okara asti chet shu iti bhavati. No chet repa अत्र गच्छन्तीषु इत्यादिषु अत्र रेपः एव नास्ति खलु. No, yeah. अत्र so no, but when this Rameshu, it's not Ramesu. So the ra shabdah api अत्र अस्ति सीतासु नदी. Oh, okay. Nadishu. Okay, asti. प्रक्रिया अत्र नास्ति. सो अहं दृष्ट्वा वक्ष्यामि. शत्वम् इति तत्र नियमः अस्ति. सो एकारः रामेषु अत्र शकारः अस्ति खलु. Yeah, Rameshu
but it's not from the rakara, not r, So but natvasya niyamam kimu? Atku pu. no. अत्र तादृशमेव इति मयापि पूर्वं चिन्तितं किन्तु अत्र अस्ति प्रक्रिया अस्ति अहं दृष्ट्वा वक्ष्यामि अग्रिमे सप्ताहे अत्र प्रक्रिया नास्ति इति भावयामि Tadishu na because dirgha. Yeah, Rameshu, yes. Rameshu. So Arnavaha is the pullinga or napumsakalinga? Arnava shabdaha, like a ocean. So it's Arnaveshu. अत्र एकारः इति एव मम चिन्तनं. Oh, okay. So I thought there was some relation between Ikaraha. अत्र पश्यन्तु इन्कोः परस्य अपदान्तस्य आदेशरूपस्य सकारस्य मूर्धन्य आदेशः भवति. Inku. Is it from the Sutrani? So in इत्युक्ते प्रत्याहारः. ऐवुन् ऋलुक् एवो तत्र दृश्यन्ते ईवु ऋलु एवो अयौ हयवर लन् तत्पर्यन्तं गच्छति प्रदर्शयति. इन्कोः परस्य सकारस्य अत्र अपदान्तस्य इति अपि अस्ति. ओके. So धन्यवादः महोदय. आरभ्य so लन् पर्यन्तं. So if it is that is why Rama Sitasu इति नास्ति. सीतासु इत्यत्र पश्यन्तु ईवु ऋलु एवो अयौ हयवर ल एते अस्ति चेत् ततः परं सकारः अस्ति चेत् सकारस्य मूर्धन्यषकारः आदेशः भवति इति अत्र नियमः. महोदय, but ayivun there is also the नास्ति इन् एव अस्ति खलु. ऐवुन् इत्यत्र इन् इति एव अस्ति. त्यजामः चेत् एव ईवु ऋलु. No, but ayivun, but there is a end, the end of that first ayivun, there is also अत्र स्पेशल नियमः अस्ति. इन पाणिनीय सूत्रेषु इन् इति सदा सर्वदा परेण नकारेण एव. So there are two sutras which ends with nakara. So अत्र एकम there are this nakara repeats twice. So in Maheshwara Sutra, if you see carefully, hakara comes to time and nakara, this murdanya nakara comes to time. There is a reason why Panini used that. He has mentioned that if you say in, it is always with the paranakara. Astu always with the paranakara. Whereas an is always with the prathamanakara. He says an, it is always ayivur. So we have to understand a lot of things before going to the sutra. So the general rule is inkoho parasya sakarasya murdanya adeshah bhavati. So atrapi apadantasya iti asti. So apadante eva asti kalu Rameshu Sita. That's why Sita akaraha asti. So it is not getting converted to murdanya shakara. What is apadantasya? Padante nasti padamadhye. Oh, apadante. Okay. So dvayoho padayoho madhye nasti padamadhye. In the formation, the process of the pada itself, this adesha happens. Okay. Astu Mahodaya. Dhanyavadah. Dhanyavadah. Did we study? There are reasons for each and every step. Did we do this in No, Malati? this is not there in Oh, it's not there. No, I don't think it's in Malati. It's not there. So before going to the sutras and all, we need to understand a lot of things. Otherwise, it is with paranakara, purvanakara, all that confusion comes. Yeah. I know. Astu Mahodaya. Tata rupam asti inkoho shatvam. Adku iti natvam. Adku iti asti chet natvam. Inko iti shatvam. Shatvasya shortcut. Okay. Rupam. Okay. Astu Mahodaya. Dhanyavadah. अस्तु समयः अपि जातः वयम् अत्र स्थगयामः किमपि प्रश्नाः सन्ति चेत् पृच्छन्तु Mahoday, all this do you learn out of your own interest, Mahoday, the sutras and everything? Sutras
and all, we did a course called Bhasha Pak 1 by Nilesh Mahodaya. So अत्र भाषा पाक अपि संस्कृतभारत्याः परीक्षा एव. तत्र भाषा पाक 1 तत्र किम् अस्ति चेत् प्रवेशपरिचय शिक्षा कोविदस्तरे यत् अस्माभिः पठितं तत्र सूक्ष्मविषयान् सङ्कलनं कृत्वा एव अत्र भवति. सो तत्र बहुषु स्थलेषु सः सूत्रं ददाति. सो तादृशं वयं सूत्रं गत्वा इदानीं गच्छन्तु, अत्र पठन्तु. मोस्ट्लि यु विल् अण्डर्स्टाण्ड्. अत्र गत्वा आदेशप्रत्ययः इति पठन्तु. Even if you are not able to understand full, you will understand a little. Otherwise, there is an English translation also. This shakara is substituted for that sa, which is so you won't understand completely, but you will understand something. So try reading that again and again. You will gradually get it. At some point, you will get it. Even if you are not able to remember everything, you can try to search for it. I forgot the rule, but something from there, Prakriya, you can go and finally search and come to the point. Mahodaya, even the Sandhi book we are not able to understand completely. Sandhi book. तादृशमेव भवति. सन्ति पुस्तके अपि आरम्भस्थले तादृशमेव भवति. So I won't recommend reading the Dhatu Pata or Sutra Pata at the level of Parichaya. But at the level of Siksha, that is why I told you, some class back, I told you that go over the Sandhi book again and again. That will make you to understand the Sutra Pata also. Gradually, it will not happen in a day, but if you go over it again and again, you will understand the Shaili, whatever it is, because it is very technically written. Ashtadhyayi is something Vaijnanika Ritya Nirmitam Pustakam asti. So without directly entering Ashtadhyayi will not help you. You have to understand a lot of preconditions before entering Ashtadhyayi. But we can read, for some purpose, we can try to read and understand something. Gradually, it will develop. You know so much, Mahodaya. Nasti atra maya purvam kinchit. So if you try to read the Bhasha Pak 1, atra so I will show that Bhasha Pak iti, it's not necessary that you have to attend the class. You can directly read. You can go to Ashtadhyayi. So courses iti asti. More courses iti asti. So atra gatva Bhasha Pak 2 and all, it's very difficult. Bhasha Pak 1 itself, it requires lot of memorization. So access course, if you go there, all the recorded sessions, old question papers, PDFs, videos, everything is available in the same place. Oh, wonderful. So if you go there, so samasa vishaye vayam kovidastaram. So this and all you have to. So at the level of after completing Siksha, you will not understand the first lesson. But after completing Kovida, you will understand. Other than that, other items are easy only. Prayena, but there are a lot of things to memorize. You can go through the videos. If you click on the video, you will get the video. Do not create PowerPoint presentation. You will get the video access, PDF. Before watching this, if you spend more than 3 hours making soulless presentation. So Bhasha Pak 1 atra gachamah chet tat sarvam atra asti. Okay. So in Ashtadhyayi, whatever we studied, Ashtadhyayi itself sarvam asti. So atra gatva vayam patitum shaknumah. Ekah janmah is not enough. Nishchayena vaktum shaknumah. So much is there, very well organized detail. If you are committed to learn, then you can read all through your life. Ajivana paryantam vayam patitum shaknumah. Yeah, oh God. So I'm saving everything for my next janma. Music, picture, Sanskrit. Sangeetam and Sanskrit for my next janma. Oh my God. Astu. Shanti mantrena samapayamah. धन्यवादः महोदय. उत्तमरीत्या भवती पाठयति. धन्यवादः. शान्ति मन्त्रं वदतु महोदय कृपया. You want me to do it?
ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादाः धन्यवादः महोदय धन्यवादः महोदय Mahoday, I have a few